दशकं 21. नववर्षिणि सप्तद्वीप आदयशः। मध्योद्भवे पुलैलवार्धमनिवर्षेः गौरीप्रधानवनिता जनमाद्रबाजी सर्वेण मन्त्रनुदिवे समुभास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वां। भद्रास्वनामक इळावृतपूर्ववर्षे भद्रस्सवोऽभिऋषिभे परिणूयमानं कल्पान्तकूटनिगमोत्तरणप्रवीणं ध्यायामि देवहयसि षदुनं भवन्तं। ध्यायामि दक्षिणकदे हरिवर्षवर्षेः प्रह्लादमुख्यपुरुषे परिषेव्यमाणम् उद्दुङ्गसान्तधवलाकृतिमेघशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तं। वर्षे प्रदीशललिता मणिकेतुमाले लीलाविशेषललितमिदशोभनाङ्गं लक्ष्म्या प्रजापतिसुदैश्च निषेव्यमाणं तस्या प्रियाय त्रिदगामधुनं भजे त्वां। रम्येभ्यदीशि खलु रम्यः नाम निक्षे तत्त्वशनादमनुवर्य सपर्यमाणं भक्तैकवत्सलमदत्सुरहस्रुबान्धं मत्स्याकृतिं भुवननाद भजे भवन्तं। वर्षं हिरण्मय समाह्वयमौक्तिदार आसीनमत्रिगदर्कटमागमाङ्गं संसेवदे पितृगणप्रवरोद्यमायं त्वं तां भजामि भगवन् प्रसन्नमात्मन्। किं सोदरेषु गुरुषु प्रेयादरण्या संसेविदो महितमन्त्रनुदि प्रभेदै तं शाकुरुक्षकनपृष्ठ करिष्टवश्मा त्वां पाहि विज्ञानयज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेविदो हनुमता दृढभक्तिभाजा सीताभिराम परमापुतरूपशाली रामात्मः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतखण्डमुख्यै त्वं साङ्ख्ययोगनुदिवे समुभास्यमान आकल्पकालमिव साधु जनाभिरक्षी नारायणो नरसक परिपाहि भूमन्। प्लक्षेनुरुख्यरूपमयिशालमग इन्दुरूपं दिव्ये भजन्ति कुसनामणिविघ्नरूपं गृक्कौसकुम्भरूपमाद वायुमसंध्यसागे ब्रह्मरूपमयि पुष्करनाम्नि लोक। सर्वैतृवादिबिरुडु प्रकरैरहैश्च पुच्चादिकेष्वविवेष्वभिकल्प्यमाने त्वं सिंसुमारवभुषा महतामुभस्य सन्ध्यासुरुन्धि नरकं मम सिन्धुसायिन्। पादाळमूलभुविशेष धनुं भवन्तं लोकैककुण्डलविराजसहस्रशीर्षं नीलाम्बरं त्रिदहं भुजगाङ्गनाभिर्जुष्टां भजे हरकदान् कुरु हेहनाद। दशकं 22. अजामिळ मोक्षः। अजामिळो नाम महीसुरापुरा सरन् विभो धर्मपदागृहाश्रमी कुरोर्किराकाननमेद्य दृष्ट्वा सुतृष्टशीलं कुलटां मदाकुलं स्वदप्रसन्दौभि तदा कृदाशय स्वधर्ममुत्सृज्य दया समारमन्। अदर्घमारी दशमी भवन् पुनर्तदो भवन्नाम युधे सुधेरधिं संवृत्यकाले यमराजकिङ्करान् भयङ्करान् त्रीनभिलक्षयन् पिया पुरामनाग्स्मृतिवासनाबलः जुहावनारायण नामकं सुतं तुराशयस्यापि तदा विनिर्गत त्वदीयनामाक्षरमात्रवैभवात् पुरोबिभेदोर्भवदीयभाषधा चतुर्भुजा पीतपडा मनोरमा। अमुं ससम्बच्च विकर्षतोपडा विमुच्यदेत्या रुद्रपलादिमि निवारिदास्ते भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्ड नमस्ति पण्डित न निष्कृति किं विदता भवातृसा मिति प्रभो तत्पुरुषापभाषिरे। स्मृतिस्मरित्या विहिता वराददय पुनन्ति पापं नलु नन्दिवासनाम् अनन्दसेवादुनिरुक्तदन्वयी मिति प्रबोध पुरुषापभाषिरे अनेन भोजन्मसहस्रकोटिभिः कृतेषु पापेष्वभिनिष्कृतिकृता यदक्रहीनाम भयाकुलो हरे इति प्रबोध पुरुषापभाषिरे नृणाम बुद्ध्या विमुकुन्दकीर्तनं व्यहत्य गौगान् महिमास्य दातृ स यदाग्निरोधांसि यदोक्षदं कथा निधि प्रबोध पुरुषापभाषिरे इदीरिदैत्यां यपटैरभाश्रुते भवत्पटानां सगणे तिरोहिते भवस्म मृत्तिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्पटैरसौ प्लरिङ्गरावेदरसङ्गितो यम त्वदङ्घ्रिभक्तेषु न कम्यदामिनि क्ररुञ्जरुध्यानि ससुक्षदिक्षिहे त्वदादवादालयनादि माम्. 23 दक्षचरितं चित्रकेतु उपाख्यानं सह. प्रासेदसुद्भगवान् अपरोहि दक्षः त्वत्सेवनं व्यथितसर्गविवृत्तिकाम आविर्बभूविदतितालसषट्पबाहु तस्मै वरं ददां सवधूमसीग्ने तस्यात्मजा त्वमयमीश पुनः सहस्रं श्रीनारदस्य वससा तव मार्गमाभू नैगात्र वासमृषये स मुमोससापं भक्तो समक्षवृषणग्रहमेव मेन षष्ट्या ततो दुहितृभिः सजृदुत्कुलकान् दौहित्रसूनरुदतस्य स विश्वरूपं त्वत्त्वोद्ववर्मिदमजाय भयन्ति रामजौ देवध्वदीयमहिमा खलु सर्वजैत्र प्रासूरसेन विषये किल चित्रकेतो पुत्राग्रहीनुप्रतरिङ्रसप्रभावात् लत्तैकपुत्रमद तत्र हदेस्पतत्नी लङ्कैरमुह्यतवस तव माययासो तं नारदस्सु सममङ्गिरसादयालुः सम्प्राभयत्तावदबदच्च सुदस्य जीवं कस्यास्मि पुत्र इति तस्य किराविमोहं त्यक्त्वा तदर्शनविदो निपृतं न्ययुङ्क्त सोऽसंश्रमन्द्रमभिनारददोदलप्त्वा दोषाय शेषबभुषो ननु ते तपस्यन् विद्याधराधिपतिता सहि सप्तरात्रे लप्यापकुण्डमधिरन् प्रभजद्भवन्तं तस्मै मृणालतवळेन सहस्रशीर्ष्णाः रूपेण पत्तनुदिसिक्तकणावृदेन प्रादुर्भवन्न शिरतो नुदिभिः प्रसन्नो दद्दत्नमनुहयक्तिरदो तताध तद्भक्तमौलिरदसोऽभि स लक्षलक्षं वर्षाणि हर्षलुमना भुवनेषु कामं लङ्गाभयद्गुणगणं तव सुन्दरीभिः सङ्गादिरेहरहितो ललितं चचार अन्त्यन्तसङ्गविलयाय भवत्पृणुन्नो नूनं सरोभ्यकिरिमाप्य महत्समाजे निस्सङ्गमङ्गकृतवल्लभमङ्गजारीं तं सङ्गरं परिहसन्नुमया शिषेब निस्सम्भ्रमतमया सितपासमोक्षः वृद्रासुरुद्वमगम्य सुरेन्द्रयोधी भक्त्या त्वमत्मतगणैः समरे विचित्रं चत्रोरभिप्रमभास्य कदपदं ते तत्सेवनेन त्रितन्द्रवतोऽत्यधोभिः तान् प्रत्यनेत्रहृदो मरुदोऽभिलेभि दुष्टाशयेऽपि सुभदैव भवन्ति सेवा तत्रासुवत्मम मां भवनाय लेश. दशकं 24 प्रह्लादचरितम्. हिरण्याक्षो भोत्री प्रवरवभुषा देव भवता हदे शोकक्रोध क्लपितरुदिते तस्य जहज हिरण्यप्रारम्भ कसिपुरमरारादिसदसि प्रदेज्ञामादेन तव किल वदार्थं मधुरिभो विदादारं घोरं सकलु तभिषित्वा न शिरद। पुरा साक्षात् कुर्वन् सुरनमर्कृदात् यैरनिधनं वरं लब्ध्वा तृप्तो जहदिह भवन्नायकमिति परीक्षन्द्रन्निद्राध हरददिवं वामगणयन् निहन्त्वं त्वाम्भूय तव पदवमार्तस्य सरिभो बहिर्दृष्टेरन्ध तदिदहृदये सूक्ष्मवभुषा न तन्नुच्चैतत्राभ्य अखिलभुवनान्दे समृगयन् पियायादं मत्वा सकलुजिदकाशी निभवृते। तदोस्यो प्रह्लाद समजनिसिदो गर्भवसिदो मुनेर्वीणापाणे अधिगत भव भक्तिमहिमा स वै जात्या दैत्य शिशिरभि समेद्येहे द्वैरतिं कदत्वद्भक्ताना भरद परमोदा हरणदा सुरारीणां हास्यं तव चरणदास्यं निजसुदे सतृष्टं दुष्टात्मा गुरुपिरसि शिक्ष शिरममुं गुरुप्रयुक्तं सासा विदमिदममत्र्याः दृढधुनुम् अहं कुर्वन् सर्वं तव चरणभक्ते बवर्ते। अधिदेशश्रेष्ठं किमधिपरिपृष्टे ददनये भवद्भक्तिं वर्या पिगतिदिदपर्या कुलकृते। गुरुभ्यो रोषित्वा सहदमधिस्येत्यभिविदन् वधो बायानस्मिन् व्यधनुद भवत् पादचरणे सशूलैराविद्ध सुबहुमदितोत्कजगणै महासर्वै दृष्टो अभ्यनसगरा हारविदुत किरीन्द्रावक्षिप्तो व्यहः परमात्मन्नयि विभो दयेन्यस्तात्मत्वा किमपि नवनीपीडामभजद। ततः सङ्घाविष्ट स पुनपुरदिष्टोऽस्य जनको गुरुक्त्या तत्केह किल वरुणपासे तमरुण कुरो सातान्नित्ये स पुनर्कान्तीत्यदनया भवद्भक्तेस्तत्त्वं परमभिविज्ञानमशिष पिता शृण्वन् बाल प्रकमखिलं तत्तुदि परं वृषान्तप्राहैनं कुलहदः कस्तोपलिमिति फलं मे वैकुण्ठ स्तव जगदां साभि सबलं सवे यत्रैलोक्यं सकलमिति तीरो यमगदी। अरे क्वासो कासो सकलजगदात्मा हरिरिति प्रबन्धे संसत्पन्थं सलितकरवोळादिसदुषा अधः पश्चाद्विष्णो न हि विदुदुमीशोऽस्मि सहसा कृपात्मन् विस्मात्मन् भवनपुरवासिन् मृडय माम्. दशकं 25 नरसिंह अवतारम्. स्तम्भे कट्यदहो हिरण्यकशिबो कर्णो समासूनयन् आकुन्नं जगदण्डकुण्डगुहरो कोरस्तव भूत्रभा श्रुद्ध्वायं किल दैत्यराजहृदये पूर्वं कदाप्यच्युतं कम्बत्कञ्चन सम्भबादसलितो अम्बोजुपूर्विष्टरा दैत्ये दिक्षु विशिष्टसाक्षुषिमः सम्बम्भणि स्तम्भत सम्बोधं न मृगात्मकं न मनुजा कारं बभुस्ते विभो किं कं भीषणमेतत्पुदमिति व्यप्रान्तसिद्धे सुरे विस्फुजत्तदवोळक्रामविगस भस्म समाजृम्भता तप्तस्वर्णसुवर्णकूनितदधि वृक्षाक्षसं सडोकेसर प्रोत्कम्बप्निकुकम्बितां परमहो जीयात वेदं बभू। व्यादद्व्याप्तमहाकिरीसमुवं कट्कोरकल्कन्मः जिह्वा निक्रमदत्सुमाय सुमः तंष्टायुकोट्टामरम्। उज्जर्बत्बलिपङ्गभीषणहनुं हस्वस्तवीयस्तर क्रीवं बीवरदोच्छदोत्कदनघ क्रूरां सुदूरोत्पणं। व्योमोलाङ्गिगनागनो भगमन प्रात्मान्निरद्धावित शब्दालुप्रकरं नमामि भवद तन्नारसिंहं बभू। नूनं विष्णुरयं निहन्य मुनिभिः प्राम्युत्कथाभीषणं दैतेन्द्रं समुपात्रबन्धमतृधा दोप्यां पृदुप्याममुं। वीरो निर्गलितोदखट्खपलगो कृष्णन् विचित्रश्रमान् व्यावृण्वन् पुनराबपादभुवन क्रासोद्यदन् वामहो। प्राम्यन्दं तिदिजादमं पुनरभि प्रोद्गृह्य दोप्यां जवा द्वारे तोरुयुगे निपात्य नगरा व्युद्गाय वक्षो भुवि। निर्भिन्नन्नदिगर्भनिर्भरगळ रक्ताम्बबद्धो स्वयं पायं पायमुदैरयोऽपि बहुज तस्मारि सिंहारभा। त्यक्त्वा तं हदमासु रक्तलहरी सिग्धो नमद्भस्मणि प्रद्युत्पत्य समस्तदैत्यपटली सागात्यमाने द्वयी। प्राम्युद्भूमिविकम्बिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोसर्वत्कचराचरं महदो दुस्त्वामदस्त्वां तवम्। तावन्मांसवभागराळवभुषं कोरन्ध्रमालाधरं वामध्ये सपमित्तरोषमुषिधिं दुर्वारकुर्वारवम्। अभ्येदुं न ससागकोऽपि भुवने दूरे सिदापीरव सर्वे सर्वविरिज्ञवासवमुगा प्रत्येकमस्तोषध। भूयोऽभ्यक्षदरोक्षधाम्नि भविता ब्रह्माज्ञपालालके प्रह्लादे पदयो नमत्य भवये कारुण्यपाराकुलः। शान्तस्वं करमस्य मूर्तिनिसमा सोऽस्रैरदोत्कायत तत्कायागमदीयवेबिनिदवरं लोकाय चानुग्रहम्। एवं नाडितरौत्रश्रेष्ठितविभो श्रीदाबनीयाभित श्रुद्यन्तस्फुटकीत सर्वमहिम युद्धन्त दत्तात्कृते। तद्दातृग्निखिलोत्तरं पुनरहो कस्मां परो लङ्घ्यते प्रह्लादप्रिय हे मरुत्पुरपदे सर्वामयात्मा हि माम्. தசகம் 26 கஜேந்திர மோக்ஷ. இந்திரத்யுத்ம பாண்டியகாண்டாதிராஜ்ய त्वद्भक्तात्मा सान्तनात्रौ कदाचि तत्सेवायाम् अग्नतीरालुलोके नैवागत्यं प्राप्तमादित्यकामम्। कुम्भो बोधे सम्प्रति क्रोधपारा तत्पादात्मात्मं हस्तिभूयं भजेति स्वत्पातैनं प्रत्यकात्सोऽभिलेभे अस्तीन्द्रत्वं तत्मृदित्यक्तिधन्यं। दुक्ताम्बोधे मद्यपाजी त्रिकूडे क्रीडन् शैले यूदयोभ्यं वसाभि सर्वान् जन्तूनत्यवदिष्टशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभ। स्वेन स्वेम्ना दिव्यदे सत्तशक्त्या सोऽयं कादे आब्जनात् कदाचि शैलाप्रान्ते कर्मदान्तःसरस्यां योदैस्तात्वं तत्पृणो नोऽभिरेम ऊहुस्तावद्देबलत्याभिशापत् ग्राही बोध तज्जले वर्तमान ऐग्राहैनं हस्तिनं पाददेश शान्त्यर्थं हि चान्त्रिदो हि स्वघानाम् त्वत्सेवाया वैभवा दुर्निरोधं युध्यन्तं तं वत्सराणं सहस्रं प्राप्ते काले तत्पदैकाक्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यजस्त्वम् आतिव्यक्तप्राक्तनज्ञानभक्ति शुण्डोक्षिप्ते पुण्डरीकैः समच्छन् पूर्वाप्यस्तन् तन्मिरिशेषात्मनिष्ठं सोऽस्रश्रेष्ठं सोन्मकादिप्रमात्मन् श्रुत्वा सोऽस्त्रं निर्गुणस्तं समस्तं ब्रह्मे साध्येनाहमित्यप्रह्लादे सर्वात्मात्मं भूरि कारुण्यवेगा तार्युक्षूढा प्रेक्षितोऽभि पुरस्ता हस्तन्द्रित्रं हस्तपद्मेन धृत्वा चक्रेणत्रं नक्रवर्यं व्यधारी गन्धर्वेऽस्मिन् मुक्तसाभे सहस्ती तत्सत्रुभ्यं प्राप्यते दीप्यते स्म एतद्वृत्तं तां समां सप्रहेयो काये सोऽयं भूयसे श्रीशयात् यद्युक्तैनं तेन सार्धं कदस्त्वं दिक्ष्णं विष्णो पाहि वादालयेश। दशकं 27 क्षीराब्धिमदनं कूर्म अवतारसः। दुर्वाससा सुरवनिदाप्तिद्यबाल्यं चक्राया स्वयमुपदाय तत्र भूयः नागेन्द्र प्रतिनुमदिति ससापचक्रं क्राक्रान्ते तदितरेदवदांसजानां साबेन प्रतिजरेद निर्जरेन्द्रे देवेभ्यः सतुरजितेषु निष्प्रभेषु सर्वात्या कमलजनमेद्य सर्वदेवा निर्वाणप्रबलवसम्भवन्तमाभू ब्रह्मा ते सुदुमहिरा शिरं तदानी प्रादुष्यन् वरदपुरपरेण दाम्ना हे देवातिथिजुगलैर्विधाय सन्धिं पीयूषं परिमददेति पर्यसास्त्वं सन्दानं कृतवति तानवै सुरौगे मन्दानं नयति मदेन मन्दरात्रिं पृष्ठेऽस्मिन् पदरविमोद्वहन् खगेन्द्रे सत्यस्वं विनिहितवान् भयभयोदौ आदाय त्रिदमदवासुकीं वरत्रा पादौ दौ विनिहित सर्वबीजजाले प्राराप्ते मदनविदो सुरारिरैस्तै याजात्वं भुजगमुगे करो सुरारी क्षुप्तात्रो क्षुभितजलदोर्ददानि दुक्तातो गुरुवरदो निमग्ने देवेशो व्यथितमेषु तत्प्रियैषीः प्राणैषी कमटतनुकडोरपृष्ठा वज्रादिरदकरपरेण विष्णो विस्तारा परिगललक्षयोजनेन अम्बोदे गुहरगदेन भस्मणा त्वं निर्मग्नं क्षितिधरनादमुन्निदेन उन्मग्ने जडिति तदा तराधरेन्द्रे निर्मेदो त्रिडमिहि सम्मदेन सर्वे आविश्य दधिगणेऽपि सर्पराजे वैवस्यं परिसमयन्नवीर्दिस्तान् उत्तामप्रमणमजपुनोत्मत्किरीन्द्र न्यस्तैगस्थिरदहस्तपङ्कजं त्वाम् अप्रान्ते विधिगिरिसाधय प्रमोदा दुत्प्रान्तानुनुविरुपातपुष्पवर्षा दैत्यौगे भुजगमुखानिलेन तप्ते तेनैव त्रिसकुलेऽपि किञ्चिदार्ते कारुण्या तव किल देववारिवाह प्रावशानमरगणान्तदैत्यसङ्घान् उद्भ्राम्या बहुदिमिनक्रचक्रवाळे तत्रातो शिरमिति देवि निर्विगारे एकस्वं करयुगकृष्णसर्पराज सम्राजन् पुलनपुरे स पाहि रोगान्। दशकं 28 लक्ष्मी स्वयंवर अमृत प्रादुर्भावसः। करलं तरलनलां पुरस्ता जलतेरुदबिजकालकालकूडम् अमरस्तुतिवादमोदनिघ्नो किरिसत्तन्निनिभौ भवत्प्रियार्थं विमदसुसुरासुरेषु जाता सुरभित्तामृषिण्यदास्त्रिदात्मन् हयरत्नमभूभितोपरत्नं द्युदुरः सा प्रसरः धानी जगदीश भवत्परा तदानी कमनीया कमला बभूव देवी अमलामवलोक्ययां विलोल सकलोऽभिसहृक्य मां बभूव लोग द्वयितत्तहृदे तदैव देव्यै तदसेन्द्रो मणिपीडिकां व्यधारी सकलोपहृदाभिषेसनीयै ऋषयस्ताश्रुतियेभिरप्यषिञ्चत् अभिषेकजलानुपाधिमुक्त त्वदभाङ्गैरविभूषिताङ्गवल्ली मणिकुण्डलभीतसेलहार प्रमुखैस्तमारमादयोस्त्वनुभूषन् वरणस्रजमातभृङ्गनादां तदधीसा कुसकुम्भमन्दयानां पदिसञ्जितमञ्जिनूपुरात्वं कलितव्रीळविलासमाससाद गिरिसत्रिहिणादि सर्वदेवान् गुणभाजो भविमुक्तदोषलेशान् अवमृञ्च सदैव सर्वरम्ये निहिताद्वयनयाभिदिव्यमाला उरसा तरसा ममानिदैनां भुवनानां जननीमनन्यभावा त्वदुरो विलसद्दधीक्षणश्री परिवृष्ट्या परिपुष्टमासभिस्वम् अधिमोहनविप्रमातदाने मदयन्ती खलु वारिणी निरागा तमसः पदवीमदात्वमेना अधिसम्माननया महासुरेभ्य तरुणाबुधसुन्दरस्तदा त्वं ननु तन्वन्धृदेति मम्बुरासे अमृतं कलशे वहन् कराभ्या महिलार्तिं हरमारुदालयेश. தசகம் 29 அமிர்தஹாரணம் ஆசுர நிகிரஹச. उद्दग्गजत्पदकरामृतं हरत्सुः दैत्येषु दानचरणाननुनीय देवा सस्यतिरोधितदेव भवत्प्रभावा दुद्यद्वयूत्यकलहातिदिजा बभूवु श्यामामृषाभि वयसाभि तनुं तदानी प्राप्तोऽभिशृङ्गचमण्डलपङ्कुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रदियुदुत्मरोजकुम्भे खाद्वं गृहाशि विभजस्व सुधामिमावी आरूढरागविवसानभियासदो मुन् विश्वस्य दे मयि कथं कुलटास्मि दैत्या इद्यालभन्नभिसुवेव सिदानदानी मोदासुधा कलसमेषु तदत्सुसात्मं दुःसेष्टितं असहवमितप्रवाणा पङ्क्तिप्रभेदविनिवेश तदेव दैत्या लीलाविलासगदिभि समदासुदां त्वम् अस्मास्वियं प्रणयनि दयुश्रेषु देषु जोषं स्थिदेष्वद समाप्य सुधां सुरेषु दद्भक्तलोकवसगो निजरूपमेद्य स्वर्भानुमर्तपरिभेदसुदं व्यलावी त्वद्दःसुधाहरणयोग्यफलं परेषु त्वत्त्वा कदेदयिसुरे खलु देव्यगृह्णन् कोरेदमूर्छतिरणे फलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहा विरासि तं कालनेमि मदमालिमुखं जगन्ध चक्रो जगानपिरिजम्बबलान् सभागान् शुक्रातुरक्षरवते नमुमौसुलेन पेनेन नारदिगिरा निरुणोरणं त्वं योषा बभूर्तनुजमोहनमाहितं ते श्रुत्वा विलोककुतूहलवान् महेश. भूतैः समं गिरिजया स कदपदं ते तुत्वा प्रभीदभिमितं त्वमद्वैतिरोध आरामसीमनिसगन्धु कदागलीला लोलायमाननयमाम कमनी मनोज्ञा त्वामेष भीक्ष विगलद्वसना मनोभू वेगादनाङ्करिपुरङ्गसमालिलिङ्ग भूयो बिवेतृदवतीमुपदाव्य देवो वीर्यप्रमोक्षविगस परमार्थभेद त्वन्मानतस्तव महत्त्वमुहासदेव्ये तद्दातृसस्त्वमवहादि निकेतनाथ. दशकं 30 वामन अवतार. चक्रेण संयदिहदो विफलर्मिहात्मा चुक्रेण जीव तदनु कृतवर्धिदोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकी चक्रे वशेष तव चक्रमुगादबीध पुत्रातिदर्शनवसादतिर्विषण्णा तं काश्यपं निजपतिं चरणं प्रपन्ना तद्भूजनं तदुदितिं ह्यभयोवृदाख्यं सात्वादमाखचरणद्वै भक्तिपूर्णा तस्यावदोद्वयिनिलीनमदेरमुष्या चामा चतुर्भुज बभूद्वयमाविरासि नम्रां सतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलभन्नयासि त्वं काश्यपे तपति सन्निदधक्तदाने प्राप्तोऽसि गर्भमदितो प्रणतो विधात्रा प्रासूदसप्रकटवैष्णवदिव्यरूपं सात्वादिशि श्रवणपुण्यतिदे भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैर्हर्षाकुले सुरगणे कृतदूर्यकोश पद्माञ्जलिं जय जयेति नुदपितृभ्यां त्वं दक्षिणे पडुदमं बडुरूपमादा ताव प्रजापतिमुगैरुपनीयमौञ्जी तण्डाजिनाक्षवलयादिपिरास्यमान ते दीप्यमान वपुरीश कृदाग्निगार्य त्वं प्रास्थिता बलिगृहं बृहदा स्वमेदम् कात्रेण भावि महिमोचितगौरवं प्राग् व्यावुन्वदेव तरणिं सलयन्नयासि छत्रं परोष्मदिरणात्मिवदा दधानो दण्डं सदा नवजनेष्विव सन्निधातुं तां नर्मदोत्तरदडे यहमेधशाला आसेदुषित्य विसुरा तव रुद्धनेत्रै पास्वान् किमेष दहनो न सनत्कुमारो योगीन कोऽयमधिचुक्रमुगै चङ्गे आनीदमासु भृगुभिर्महसाभिभूतै त्वां रम्यरूपमसुरपुलगाभृदाङ्ग भक्त्या समेत सुकृति परिणज्जपादौ तद्दोयमन्वधृतमूर्तिनितीर्थतीर्थं प्रह्लादवंसजदया कृतिभिर्विजेषु विश्वासदोनुतदितं तिथिजोऽभिलेभे यत्ते पदाम्बुकिरिसस्य शिरोभिलास्यं सत्वं विभो गुरुपुरालय पालयेध.